ராதே கிருஷ்ணா நான் பாப்ரேட் ரேவதி பேசுறேன் மகாவிஷ்ணுவின் அருளாலும் நாராயண பட்டத்திரியின் அருளாலும் இந்த நாராயணியம் கற்றுக் நமது குரு கோவை புவனேஸ்வரி அம்மாவிற்கு பல வந்தனங்கள் கூறி இந்த தசகம் இருபத்தி ஏழை சொல்ல ஆரம்பிக்கின்றேன் தசகம் இருபத்தி ஏழு அமிர்தவதனம் கல்யத்தாம் ராகம் दुर्वासा सुरवनिदाप्त दिव्यमाल्यम् सक्राय स्वयम् उपतायत द्रवूयः नागेन्द्र प्रतिमृदि देशसाबचक्रम् काक्षान्दिस्मतित हरदेवतां सजानाम् साबेन प्रतित जरेत निर्झरेन्द्रे देवेष्वाप्यसुरेर्जिदेषु निष्प्रवेशो सर्वात्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समम् भवन्तमाभुः प्रादुष्यन् तदानीम् प्रादुष्यन्वरदपुरपरेणताम्ना हे देवातिरिजकुलैर्विदाय सन्तिं पीयूषं परिमददेति पर्यसास्त्वम् सन्तानं कृतवति तान वैसुरौके मन्तानं नयति मदेन प्रष्ठेस्मिन् पदरमिवोद्वकङ्ककेन्द्री सत्यस्त्वम् विनिहित वा भयभयोदौ आदायत्रुतमद वासु किम्बरत्रा पातो दौ विनिहित सर्वबीजाले जा प्रारप्ते मदनविदौ सुरासुरैस्तै व्याजात्वम् भुजगमुके करो सुरारीन् सोऽधातौ सुविदजलोदरे सो तदाने दुक्ताब्धौ गुरुधरभारदो निमग्ने देवेषु व्यधितदमेषु तत्प्रियैषी प्राणैषि कमडतनुम् तडोरपृष्टाम् सर्वत्र गोविन्दनामसंकीर्तनं गोविन्दा गोविन्द वज्रादि स्थिरतरकर्परेण विष्णो विस्तार परिकतलक्षयोजनेन अम्बोदे गुगरगदेन वष्मणा त्वं निर्मग्नं चितितरनादमुन्निते नेत उन्मग्निडिति तदातरातरेन्द्रे निर्मेदुर्दृढमिह सम्मदेन सर्वे आविष्यद्विदय कनेऽपि सर्वराजे वैवश्यं परिसमयन्न विवृदस्ताम् उत्तामप्रमणजगोन्नमत् किरीन्द्र न्यस्तैकस्तिरदरहस्तपङ्गजम् त्वाम् अप्रान्दे विधिगिरिसदाय प्रमोदा उत्प्रान्दा नुनुगुरुपात पुष्पवर्षाः दैत्यौके पुजगमुकानिलेन तप्ते तेनैव त्रितसकुले विकिञ्जितार्ते कारुण्याद्धव किल हा प्रावशन् नमरकणान्न दैत्यशङ्कान् उत्प्राम् यत् बहुतिमिनक्रचक्रवाले तत्राब्धौ ये

కరలం తరలా నలం పురస్తార్ జలతే రుద్ విజ కాల కాల కూడం అమరస్తు దివాద మోద నిక్నహ కిరి సస్తన్ని బబా ఉబాద ప్రియార్తం నమ పార్వధి � सुसुरा सुरे सुजाता सुरभिस्तामृषिशून्यता स्त्रितामन् हयरत्नमबूदेवरत्नम् द्युदरुःसा सरस सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्ययाम् विलोलः सकलो विस्पृहयाम्बभूवलोकः द्वै दकृते तदैव देव्यै त्रिदश इन्द्रियो मणिपीटिकाम् व्यदारे सकलोपकृताभिशेषणीयै ऋषयस्तां श्रुतिकीर्तिरभ्य अभिषेक जलानुपाधिमुक्त वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलबीदचेलहार प्रमुखस्ताममराधयोन्वभूषन् वरनस्रज मातभृङ्गनादां कुसकुम्भमन्दयाना पदशिञ्जितमञ्जुनू पुरात्माम् कलितव्रीलविलासमाससादम् किरिसत्रुहीनादि सर्वदेवान् गुणपाजोऽप्यविमुक्तदोषलेसान् अवम् रुष्य सदैव ये उरसा तरसा भुवनानाम् जननीमनन्यभावम् वदु रोविलः परिपुष्टमास विश्वम् अधिमोहन विप्रमतदानीम् मदयन्ति खलु वारुणी दश தமச பதவீ மீனா மதிசம்மாசுரே தருணம்புத சுந்தர்த்தம் நன்வீம்பு அமத்தம் கலசேவன் கரப்பம் அகிளாதிலேசே நாராயண அகிலகவன் நமஸே సర్వత్ర గోవిందమ సంకీర్తనం గోవిందా గోవిందోవింద